अथात ऋतुचर्याध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः विसङ्ख्यैर्माघाद्यैः क्रमात् षडृतवः स्मृताः। शिशिरोऽथ वसन्तश्च ग्रीष्मो वर्षा शरद्धिमाः। शिशिराद्यास्त्रिभिस्तैस्तु विद्यादयनमुत्तरम्। आदानञ्च तदा दत्ते नृणां प्रतिदिनं बलम्। तस्त्यर्थतीक्ष्णोष्णरूक्षा मार्गस्वभावतः। आदित्यपवनाः सौम्यान् क्षपयन्ति गुणान् भुवः। तिक्तः कषायः कटुको बलिनोऽत्र रसाः क्रमात्। तस्मादादानमाग्नेयं ऋतवो दक्षिणायनम्। वर्षादयो विसर्गश्च यद्बलं विसृजत्ययम्। सौम्यत्वादत्र सोमो हि बलवान् हीयते रविः। मेघवृष्ट्यनिलैः शीतैः शान्ततापे महीतले। स्निग्धाश्चेहाम्लवणमधुरा बलिनो रसाः। वृष्टिधर्मेऽल्पं बलं मध्यन्तु शेषयोः। बलिनः शीतसंरोधाद्धेमन्ते प्रबलो नलः। भवत्यल्पेन्धनो धातून् सपचेद्वायुनेरितः। अतो हिमेऽस्मिन् सेवेतस्वाद्वं ललवणात्रसान्। दैर्घ्यान्निशानामेतर्हि प्रातरेव बुभुक्षितः। अवश्यकार्यं सम्भाव्य यथोक्तं शेये लयेदनु। वातघ्नतैलैरभ्यङ्गं मूर्ध्नितैलं विमर्दनम्। नियुद्धं कुशलैः सार्धं पादाघातं च युक्तितः। कषायापरुतस्नेहस्ततस्नातो यथाविधि। कुङ्कुमेन सदर्पेण प्रदिग्धो गुरुधूपितः। स्निग्धान् फलं पृष्टं गौडमच्छसुरां सुराम्। गोधूमपिष्टमाशेक्षुक्षीरोत्थविकृतिः शुभाः। नवमन्नं वसान्तैलं शौचकार्ये सुखोदकम्। प्रावाराजिनकौशेयप्रवेणीकौ च वास्तृतम्। उष्णस्वभावैर्लघुभिः प्रावृतः शयनं भजेत्। युक्त्यार्ककिरणान् स्वेदं पादत्राणं च सर्वदा। पीवरोरुस्तनः श्रोण्यः समदाः प्रमदाः प्रियाः। हरन्ति शीतमुष्णाङ्ग्यो धूपकुङ्कुमयौवनैः। अङ्गारतापसन्तप्तगर्भभूवेश्मचारिणः। शीतपारुष्यजनितो न दोषो जातु जायते। अयमेव विधिः कार्यः शिशिरेऽपि विशेषतः। तदा हि शेएतमधिकं रौक्ष्यं चादानकालजम्। कफश्चितो हि शिशिरे वसन्तेऽर्कांशुतापितः। हत्वाग्निं कुरुते रोगानतस्तन्त्वरया जयेत्। तीक्ष्णैर्वमननस्याद्यैर्लघुरूक्षैश्च भोजनैः। व्यायामोद्वर्तनाघातैर्जित्वा श्लेष्माणमुल्बणम्। स्नातोऽनुलिप्तः कर्पूरचन्दना गुरुकुङ्कुमैः। पुराणयवगोधूमक्षौद्रजाङ्गलशूल्यभुक्। सहकाररसोन्मिश्रानास्वाद्यप्रिययार्पितान्। प्रियास्य सङ्गसुरभीन् प्रियानेत्रोत्पलाङ्कितान्। सौमनस्य कृतो हृद्यान्वयस्यैः सहितः पिबेत्। निर्गदानासवारिष्टसीधुमार्द्वीकमाधवान्। शृङ्गबेराम्बुसाराम्बुमध्वम्बुजलदाम्बु च। दक्षिणानिलशीतेषु परितो जलवाहिषु। अदृष्टनष्टसूर्येषु मणिकुट्टिमकान्तिषु। परपुष्टविघुष्टेषु कामकर्मान्तभूमिषु। विचित्रपुष्पवृक्षेषु काननेषु सुगन्धिषु। गोष्ठीकथाभिश्चित्राभिर्मध्याङ्गमयेत् सुखी। गुरुशीतदिवा स्वप्नस्निग्धाम्लमधुरां त्यजेत्। तीक्ष्णारतितीक्ष्णांशुर्ग्रीष्मे संक्षिपतीव यत्। प्रत्यहं क्षीयते श्लेष्मा तेन वायुश्च वर्धते। अतोऽस्मिन् पटुकट्वं लव्यायामार्ककरां त्यजेत्। भजेन्मधुरमेवान्नं लघुस्निग्धं हिमन्द्रवम्। सुशीततो यसिक्ताङ्गो लिह्यात्सक्तून् सशर्करान्। मद्यन्न पेयं पेयं वा स्वल्पं सुबहुवारि वा। अन्यथा शोषशैथिल्यदाहमोहान् करोति तत्। कुन्देन्दुधवलं शालिमश्नीयाज्जागलैः फलैः। पिबेद्रसन्नातिघनं रसालां रागखाण्डवौ। पानकं पञ्चसारं वा नवमृद्भाजने स्थितम्। मोचचोचदलैर्युक्तं साम्लं मृन्मयशुक्तिभिः। पाटलावासितं चाम्भः सकर्पूरं सुशीतलम्।
शशाङ्ककिरणान् भक्ष्यान् रजन्यां भक्षयन् पिबेत् ससितं माहिषं क्षीरं चन्द्रनक्षत्रशीतलम् अभ्रङ्कशमहाशालतालरुद्धोष्णरश्मिषु वनेषु माधवीश्लिष्टद्राक्षास्तबकशालिषु सुगन्धिहिमपानीयसिच्यमानपटालिके कायमाने चिते च्यूतप्रवालफललुम्बिभिः कदलीदलकह्लारमृणालकमलोत्पलैः कोमलैः कल्पिते तल्पे हसत्कुसुमपल्लवे मध्यन्दिनेऽर्कतापार्तस्वप्याद्धारागृहेऽथवा पुस्तस्त्रीस्तनहस्तास्य प्रवृत्तो क्षीरवारिणी निशाकरकराकीर्णे सौधपृष्ठे निशासु च आसना स्वस्थचित्तस्य चन्दनार्द्रस्य मालिनः निवृत्तकामतन्त्रस्य सुसूक्ष्मतनुवाससः जलार्द्रास्तालवृन्तानि विस्तृताः पद्मिनीपुटाः उत्क्षेपाश्च मृदूत्क्षेपा जलवर्षिहिमानिलाः कर्पूरमल्लिकामालाहाराः सहरिचन्दनाः मनोहरकललापाः शिशवः सारिकाः शुकाः मृणालवलयाः कान्ताः प्रोत्फुल्लकमलोज्ज्वलाः जङ्गमा इव पद्मिन्यो हरन्ति दयिताः क्लमम् आदानग्लानवपुषामग्निः सन्नोऽपि सीदति वर्षासु दोषर्दुष्यन्ति तेऽम्बुलम्बाम्बुदेम्बरे सतुषारेण मरुता सहसा शीतलेन च भूबाष्पेणाम्लपाकेन मलिनेन च वारिणा वह्निनैव च मन्देन तेष्वित्यन्योन्यदूषिषु भजेत्साधारणं सर्वमूष्मणस्ते जनम् च यत् आस्थापं शुद्धतनुर्जीर्णन्यं रसान् कृतान् जाङ्गलं पिशितं यूषान्मध्वरिष्टं चिरन्तनम् मस्तु सौवर्चलाढ्यं वा पञ्चकोलावचूर्णितम् दिव्यं कौपं श्रुतं चाम्भो भोजनं त्वतिदुर्दिने व्यक्तां ललवणस्नेहं संशुष्कं क्षौद्रवल्लघु अपादचारी सुरभिः सततं धूपिताम्बरः हर्म्यपृष्ठे वसेद्बाष्पशीतशीकरवर्जिते नदीजलोदमन्थाः स्वप्नायासातपांस्त्यजेत् वर्षाशीतोचिताङ्गानां सहसैवार्करश्मिभिः तप्तानां सञ्चितं वृष्टौ पित्तं शरदि कुप्यति तज्जयाय घृतं तिक्तं विरेको रक्तमोक्षणम् तिक्तं स्वादुकषायं चक्षुधितोऽन्नं भजेल्लघु शालिमुद्गसिता धात्री पटोलमधुजाङ्गलम् तप्तं तप्ताशु किरणैः शीतं शीतांशुरश्मिभिः समन्तादप्यहोरात्रमगस्त्योदयनिर्विषम् शुचिहंसोदकन्नाम निर्मलं मलजिज्जलम् नाभिष्यन्ति न वा रूक्षं पानादिष्वमृतोपमम् चन्दनो क्षीरकर्पूरमुक्तास्रग्वसनोज्ज्वलः सौधेषु सौधधवलाञ्चन्दिकां रजनीमुखे तुषारक्षारसौहित्यदधितैलवसातपान् तीक्ष्णमद्यदिवा स्वप्नपुरो वातान् परित्यजेत् शीतेजासुचां स्त्रीन् वसन्तेन्त्यान् रसान् भजेत् स्वादुन्निदाघे शरदि स्वादुतिक्तकषायकान् शरद्वसन्तयोरूक्षं शीतं घर्मघनान्तयोः अन्नपानं समासेन विपरीतमतोऽन्यदा नित्यं सर्वरसाभ्यासस्वस्वाधिक्यमृतावृतौ ऋत्वोरन्त्यादिसप्ताहावृतुसन्धिरिति स्मृतः तत्र पूर्वो विधिस्त्याज्यः सेवनीयोपरः क्रमात् असात्म्यजाहिरोगाः स्युः सहसा त्यागशीलनात् इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भटविरचितायामष्टाङ्गहृदयसंहितायां सूत्रस्थाने ऋतुचर्या नाम तृतीयोऽध्यायः।